श्रीमल्लारीहृदयस्तोत्रम्। श्रीगणेशाय नमः। अथ ध्यानम्। ध्यायेन्मार्तण्डरूपम् अचलचलविभुम् कोटिसूर्यप्रकाशम् आनन्दं विश्ववन्द्यं सकलजनकरं कर्मधर्मादिनाथम् अश्वं बोधावरूढं परमविरलं श्रीकोटिकन्दर्पदर्पम् श्रीमन्मल्लारिराजं विजय जयकरं माळसाकान्तसिद्धम्। ॐ मार्तण्डभैरव खण्डेराय माळसाकान्त नमो नमः। पूर्वे श्वेताम्बरं देवम् अग्नेयां रुद्रभैरवम् दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवम् पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिं सिद्धान्तम् ईशान्यां शिवकर्पूरम् ऊर्ध्वे कालविरूपाय अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं यणकोटिस्वरूपिणम् एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजयी सर्वकामार्थं क्षेत्रपालमहीपते भ्रुवोर्मध्ये तु ओङ्कारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तको देवो नासिके कामहारकः मुखे मुक्षनाथाय कण्ठं कर्मकलामृतः हृदयं हरिलिङ्गाय कन्धे कर्महरिप्रियम् पृष्ठे प्रलयरुद्राय उदरे उदयार्कजम् मध्ये रक्षतु कारार्थी नाभीनारदगायते गुह्यं गुरुपथात्माय जङ्घे जीवप्रदोऽवतु जानुमण्डलजानाथ पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवमङ्गेषु दिव्यस्य मार्तण्डस्वरूपिणम् प्रथमं काशीनाथाय द्वितीयं पञ्चलिङ्गयोः तृतीयं प्रेमलिङ्गाय चतुर्थं देवरूपिण्यै पञ्चमं पञ्चप्राणाय षष्ठं षड्भुजक्षेमकम् सप्तमं सपाकं सिद्धिः अष्टमम् अम्बिकाप्रियम् नवमं नागनाथं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिर्लिङ्गयोः त्रयोदशं त्रियोगी च चतुर्दशं भुवनत्रयं पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिरे सप्तदशं गुह्यरूपम् अष्टादशं च अब्जकम् नवदशं नैसर्गिकदेवी तन्नो देवी प्रसन्नता एकोनविंशति नामानि विश्वम्भर स्वरूपस्य ज्ञानसिद्धिर्भवेत् प्राप्तिः एकादशं जपञ्जले श्मशाने दशवारं च सप्तवारं पठेन्नरः दशपाठं सर्वपगो भवेत् हानिः संग्रामे विजयी भवेत् अश्वत्थं बिल्वं मन्दारं चन्दनं धातुपञ्चकम्
श्यामा सुगन्धिकदम्बा नववारं पठेत् सुखम् मन्त्रसिद्धिर्नवरात्रेण अष्टरात्रं च दैवतम् पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका एवं हृदयं मार्तण्डं पाठं शुभकुलं जयः मार्तण्डक्षेत्रमान्यो वा कर्मधर्म सुखो वहम् एवं विशान्ति ते कार्यं मार्तण्ड रूपदर्शिनम् भावार्थतारको देव परब्रह्म स्वरूपिणीम् इति श्रुति स्मृति योगार्णव श्रीमार्तण्डावतार प्रोक्तम् ईश्वर पार्वती संवादे श्रीमल्लारी हृदय सम्पूर्णम्।